श्रीगणेशाय नमः। अथ श्रीनवग्रहस्तोत्रम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। दधिशङ्खतुषाराभं क्षीरोदानवसंभवम्। नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। धरणिगर्भसंभूतं विद्युत्कान्तिसमप्रभम्। कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियं कलिकाश्यामं रूपेण प्रतिमं बुधं। सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं। बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। हिमकुण्डमृणालाभं दैत्यानां परमं गुरुं। सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसंभूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनम्। सिंहिकागर्भसंभूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पसंकाशं तारकाग्रहमस्तकं। रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासभगवद्गीतं यः पठेत् सुसमाहितः। दिवावायदिवारात्रौ विघ्नशान्तिर्भविष्यति। नरनारीनृपाणां च भवेत् स्वप्ननाशनम्। ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजाः पीडास्तस्काराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति। व्यासो ब्रूते न संशयः। इति श्रीवेदव्यासविरचितं नवग्रहस्तोत्रं सम्पूर्णम्।